ఓం గం గణపతయే నమః గుం గురుభ్యో నమః సం సరస్వత్యై నమః శ్రీ గురుభ్యో నమః అథ చండీ సప్తశతీమాలా మంత్రరాజ శ్రవణపారాయణం ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః అయం ముహూర్తః సుముహూర్తో అస్తు సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత శుభఫలవాప్తిరస్తు ఓం గం గణపతయే నమః ఓం భద్రం దదాతు ఓం శాంతిః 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 शुद्धस्फटिकसङ्काशं सच्चिदानन्दविग्रहं दातारं सर्वकामानां कामेश्वरमुपास्महे कामेश्वरीं परामीडेकादिहादिस्वरूपिणीं मातृकावर्णलिप्ताङ्गीं महाश्रीचक्रमध्यगां काल्यै लक्ष्मी सरस्वत्यै चण्डिकायै नमोऽस्तुते अविद्यापाशहृदयग्रन्थिं विस्रंस्य मुञ्जमाम् नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तन्तोडकं वार्तिकारमन्यान् अस्मद्गुरोन् सन्ततमानतोऽस्मि नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रीमात्रे नमः अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष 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 पूर्वोक्त एवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थं मम हितार्थंच सहितेन लोकहितार्थं चण्डीपरदेवता परिपूर्णकृपाकटाक्ष अनुग्रहसिद्ध्यर्थं महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चण्डीपरदेवतामुद्दिश्य चण्डीपरदेवताः प्रीतये कवच अर्गल कीलक श्रवणपठनपूर्वक नवार्णमन्त्रनामस्मरणसहितेन रात्रिसूक्त पूर्वकं देवी सूक्तसहितेन नवार्णमन्त्रनामस्मरणसहितेन रहस्यत्रय पठनान्तं श्रीचण्डी सप्तशतीमाला मन्त्रराज श्रवणपारायणं करिष्ये गुं गुरुभ्यो नमः गं गणपतये नमः दुं दुर्गायै नमः क्षं क्षेत्रपालकाय नमः अपसर्पन्तु ये भूता भुवि संस्थिताः ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाग्निया भूर्भुवस्सुवरोमिति दिग्बन्धः सप्तवार शापोद्धारमन्त्रं चण्डीपरदेवतार्पणमस्तु 21 वार उत्कीर्णमन्त्रजपं चण्डीपरदेवतार्पणमस्तु नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृतां सरस्वती नमस्तुभ्यं वरदे कामरूपिणी पाठ्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 ओम गम गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्री गुरुभ्यो नमः अथ देव्याः कवचम् ओम अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं नवार्णो मन्त्रशक्तिः दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ओम नमश्चण्डिकायै ओम मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदा प्रोक्ता नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रनुसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्याः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं चाशारङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च
धारयन्त्यायुधानीत्थं देवानाञ्च हिताय वै। महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणे रक्षतु वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी रक्षेदुदीच्यां कौमारी ईशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद्वैष्णवी तथा एवं दशदिशो रक्षेत् चामुण्डा शववाहना। जया मे चाग्रतस्थातु विजया स्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षेत् उमा मूर्ध्निर्व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपौलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठमध्ये च चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके। कामाक्षी चुबुकं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी खड्गधारिण्युभौ स्कन्धौ बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेत् अम्बिका च अङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी। स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदयं ललिता देवी ह्युदरे शूलधारिणी। नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा भूतनाथा च मेढ्रं च ऊरू महिषवाहिनी। कट्यां भगवतीं रक्षेज्जानुनी विन्ध्यवासिनी। जङ्घे महाबले प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंही च पादपृष्ठौ मितोजसी। पादाङ्गुली श्रीधरी च पादाधस्थलवासिनी नखान् दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थि मेधांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्यात् सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी। प्राणापानौ तथा व्यानसमानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी। गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेद्विजया सर्वतस्थिताः रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकन्न गच्छेतु यदीच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यं यं चिन्तयते कामं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। दैवी कला भवेत् तस्य त्रैलोक्ये चापराजितः जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं वापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजाः कुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी। देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः। इति भगवत्याः कवचं जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ देव्याः अर्गलः।
अस्य श्री अर्गलस्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता मन्त्रोदिता देव्यो बीजं नवार्णो मन्त्रशक्तिः सप्तशती मन्त्रस्तत्त्वं जगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गत्वेन अर्गलाजपे विनियोगः। ओं नमश्चण्डिकायै। मार्कण्डेय उवाच जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। मधुकैटपविद्रा विविधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवी देवी सौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवि परं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं मां कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्रसंस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या तथाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथा पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्ननिघृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपतिसद्भावपूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनोद्दामदत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशतीसङ्ख्यावरमाप्नोति सम्पदः इति श्रीमार्कण्डेयपुराणे देव्या अर्गलः। हरिः ओम्। ओं गं गणपतये नमः। गुं गुरुभ्यो नमः। सं सरस्वत्यै नमः। अथ भगवत्याः कीलकम्। अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वतीदेवता मन्त्रोदिता देव्यो बीजं नवार्णो मन्त्रशक्तिः श्रीसप्तशतीमन्त्रस्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे जपे विनियोगः। ओं नमश्चण्डिकायै। ओं ऋषिरुवाच विशुद्धज्ञानदेहाय त्रिवेदी ज्ञानचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीयान्मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्छगुह्यञ्चकारसः समाप्तिर्न च पुण्यस्यातां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलां विधायैनां नित्यं जपति सस्फुटं ससिद्धः सकनः सोऽपि गन्धर्वो जायते वने न चैवाप्यटतस्तस्य भयं क्वापीह जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्
ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किञ्चनैः इति भगवत्याः कीलकं हरिः ओम्। ओम गम गणपतये नमः गुम गुरुभ्यो नमः सं सरस्वत्यै नमः। चंडी नवार्ण मंत्र जपं करिष्ये। विदाउट उपदेशा दिस मंत्र कांट डू। इन हिंदी नवार्ण मंत्र बिना उपदेश के सिद्धि नहीं होता। इसका जाप और प्रयोग करने के लिए गुरु दीक्षा अनिवार्य है। भक्त केवल पाठ श्रवण और देवी नामस्मरण कर सकते हैं। తెలుగులో నవార్ణ మంత్రం గురు ఉపదేశం లేకుండా జపించరాదు. ఇది చేయడానికి గురు దీక్ష తప్పనిసరి. భక్తులు మాత్రం పారాయణం వినడం, పఠనము, ದೇವಿ ನಾಮಸ್ಮರಣ చేయవచ్చు. ಇನ್ ಕನ್ನಡ ನವಾರ್ಣ ಮಂತ್ರ ಉಪದೇಶವಿಲ್ಲದ ಜಪ ಮಾಡಬಾರದು. ಇದಕ್ಕೆ ಗುರು ದೀಕ್ಷೆ ಅತ್ಯವಶ್ಯಕ. ಭಕ್ತರು ಪಾರಾಯಣ, ಶ್ರವಣ ಮತ್ತು ದೇವಿ ನಾಮಸ್ಮರಣ ಮಾತ್ರ ಮಾಡಬಹುದು. ಶಿವಾಯ ಗುರವೇ ನಮಃ. ಓಂ ಗಂ ಗಣಪತಯೇ ನಮಃ ಗುಂ ಗುರುಭ್ಯೋ ನಮಃ ಸಂ ಸರಸ್ವತ್ಯೈ ನಮಃ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅಥ ಪೌರಾಣಿಕ ರಾತ್ರಿ ಸೂಕ್ತ ಪಾರಾಯಣಂ. ಓಂ ವಿಶ್ವೇಶ್ವರೀಂ ಜಗದ್ಧಾತ್ರೀಂ ಸ್ಥಿತಿಸಂಹಾರಕಾರಿಣೀಂ ನಿದ್ರಾಂ ಭಗವತೀಂ ವಿಷ್ಣೋರತುಲಾಂ ತೇಜಸಃ ಪ್ರಭುಃ ಬ್ರಹ್ಮ ಉವಾಚ ತ್ವಂ ಸ್ವಾಹಾ ತ್ವಂ ಸ್ವಧಾ ತ್ವಂ ಹಿ ವಷಟ್ಕಾರಸ್ವರಾತ್ಮಿಕಾ ಸುಧಾ ತ್ವಮಕ್ಷರೇ ನಿತ್ಯೇ ತ್ರಿಧಾ ಮಾತ್ರಾತ್ಮಿಕಾ ಸ್ಥಿತಾ ಅರ್ಧಮಾತ್ರಾ ಸ್ಥಿತಾ ನಿತ್ಯಾಯಾನುಚ್ಚಾರ್ಯಾ ವಿಶೇಷತಃ ತ್ವಮೇವ ಸಂಧ್ಯಾ ಸಾವಿತ್ರೀ ತ್ವಂ ವೇದ ಜನನೀ ಪರಾ ತ್ವಯೇತದ್ಧಾರ್ಯತೆ ವಿಶ್ವಂ ತ್ವಯೇತತ್ಸೃಜ್ಯತೆ ಜಗತ್ ತ್ವಯೇತತ್ಪಾಲ್ಯತೆ ದೇವಿ ತ್ವಮುತ್ಸ್ಯಂತೆ ಚ ಸರ್ವದಾ ವಿಸೃಷ್ಟೌ ಸೃಷ್ಟಿರೂಪಾ ತ್ವಂ ಸ್ಥಿತಿರೂಪಾ ಚ ಪಾಲನೆ ತಥಾ ಸಂಹೃತಿರೂಪಾಂತೆ ಜಗತೋಸ್ಯ ಜಗನ್ಮಯೇ ಮಹಾವಿದ್ಯಾ ಮಹಾಮಾಯಾ ಮಹಾಮೇಧಾ ಮಹಾಸ್ಮೃತಿಃ ಮಹಾಮೋಹಾ ಚ ಭವತಿ ಮಹಾದೇವಿ ಮಹಾಸುರಿ ಪ್ರಕೃತಿಸ್ತ್ವಂ ಹಿ ಸರ್ವಸ್ಯ ಗುಣತ್ರಯ ವಿಭಾವಿನಿ ಕಾಲರಾತ್ರಿರ್ಮಹಾರಾತ್ರಿ ಮೋಹರಾತ್ರಿಶ್ಚ ದಾರುಣಾ ತ್ವಂ ಶ್ರೀಸ್ತ್ವಮೀಶ್ವರಿ ತ್ವಂ ಹ್ರೀ ತ್ವಂ ಬುದ್ಧಿರ್ಬೋಧಲಕ್ಷಣ ಲಜ್ಜಾ ಪುಷ್ಟಿಸ್ತಥಾ ತುಷ್ಟಿಃ ತ್ವಂ ಶಾಂತಿಃ ಕ್ಷಾಂತಿರೇವ ಚ ಖಡ್ಗಿನಿ ಶೂಲಿನಿ ಘೋರಾ ಗದಿನಿ ಚಕ್ರಿಣಿ ತಥಾ ಶಂಖಿನಿ ಚಾಪಿನಿ ಬಾಣಭುಷುಂಡಿ ಪರಿಘಾಯುಧ ಸೌಮ್ಯಾ ಸೌಮ್ಯತರಾ ಶೇಷಾ ಸೌಮ್ಯೇಭ್ಯಸ್ತ್ವತಿ ಸುಂದರಿ ಪರಾಪರಾಣಾಂ ಪರಮಾ ತ್ವಮೇವ ಪರಮೇಶ್ವರಿ ಯಚ್ಚ ಕಿಂಚಿತ್ ಕ್ವಚಿದ್ವಸ್ತು ಸತಸದ್ವಾಖಿಲಾತ್ಮಿಕೆ ತಸ್ಯ ಸರ್ವಸ್ಯ ಯಾ ಶಕ್ತಿಃ ಸಾ ತ್ವಂ ಕಿಂ ಸ್ತೂಯಸೇ ಮಯಾ ಯಯಾ ತ್ವಯಾ ಜಗತ್ಸ್ರಷ್ಟಾ ಜಗತ್ಪಾತ್ಯತ್ತಿಯೋ ಜಗತ್ ಸೋಪಿ ನಿದ್ರಾವಶಂ ನೀತಃ ಕಸ್ತ್ವಾಂ ಸ್ತೋತು ಮಹೇಶ್ವರಃ ವಿಷ್ಣುಃ ಶರೀರಗ್ರಹಣಮಹಾಮೀಶಾನ ಏವ ಚ ಕಾರಿತಾಸ್ತೆ ಯತೋತಸ್ತ್ವಾಂ ಕಸ್ತೋತುಂ ಶಕ್ತಿಮಾನ್ ಭವೇತ್ ಸಾ ತ್ವಮಿತ್ತಂ ಪ್ರಭಾವೈಃ ಸ್ವೈರುದಾರೈರ್ದೇವಿ ಸಂಸ್ತುತಾ ಮೋಹಯೈತೌ ದುರಾಧರ್ಷಾವಸುರೌ ಮಧುಕೈಟಭೌ ಪ್ರಬೋಧಂಚ ಜಗತ್ಸ್ವಾಮೀ ನೀಯತಾಮಚ್ಯುತೋ ಲಘು ಬೋಧಶ್ಚಕ್ರಿಯತಾಮಸ್ಯಾ ಹಂತುಮೇತೌ ಮಹಾಸುರೌ इति भगवत्याः रात्रिसूक्तं सम्पूर्णम्। ओम गम गणपतये नमः गुम गुरुभ्यो नमः सं सरस्वत्यै नमः श्री गुरुभ्यो नमः। ओम अस्य श्री सप्तशती स्तोत्रमाला मंत्रराजस्य ब्रह्म विष्णुरुद्रार्षयः गायत्री तृष्टुगनुष्टुप् छन्दांसि श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि नंदा शाकंबरी भीमा शक्तयः अग्निर्वायुः सूर्यस्तत्त्वानि ऋग्यजुः सामवेदाध्यानानि श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडी परदेवता परिपूर्ण कृपा कटाक्षानुग्रह सिद्ध्यर्थे सर्वरक्षा सहितेन सानुकूल रूपेण सर्वत्र विजय प्राप्त्यर्थे चंडी सप्तशती माला मंत्रराज पारायणे श्रवण पारायणे पठने विनियोगः। ओम खड्गनी शूलिनी घोरा गदनी चक्रिणी तथा शंकिनी चापिनी बाणभुषुंडी परिघायुधा अंगुष्टाभ्यां नमः शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घंटा स्वनेन नः पाहि चापद्या निस्वनेन च तर्जिनीभ्यां नमः प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी मध्यमाभ्यां नमः सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् अनामिकाभ्यां नमः खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते करतलकरपृष्ठाभ्यां नमः
खड्गिनी शूलिनी घोरगदनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुजुण्डी परिखायुधा हृदयाय नमः। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्या निस्वनेन च शिरसे स्वाहा। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि शिखायै वषट्। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरञ्चिते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् कवचायुहुं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। नेत्रत्रयाय वौषट् सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते। अस्त्राय फट् भूर्भुवस्वरोम् इति दिग्बन्धः। अथ अक्षमाला कमल बाण खड्ग वज्र गदा चक्र त्रिशूल परशु शंख घंटा पाश शक्ति दंड चर्म चाप पान पात्र कमंडलुः इत्यष्टादश मुद्राः यद्वा धेनु योनि मुद्रे प्रदर्श्य ध्यायेत्। ध्यानं खड्गञ्चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुङ्कैटभम् अक्षस्रक्परशो गदेषु कुलिशं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभां सेवे सैरिभमर्दिनीं ह्यमहां लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। लं पृथिवीतत्त्वात्मिकायै चण्डीपरदेवतायै नमः। गन्धं परिकल्पयामि। हम आकाशतत्त्वात्मिकायै चण्डीपरदेवतायै नमः। पुष्पं परिकल्पयामि। यं वायुतत्त्वात्मिकायै चण्डीपरदेवतायै नमः। धूपं परिकल्पयामि। रं वह्नितत्त्वात्मिकायै चण्डीपरदेवतायै नमः। दीपं परिकल्पयामि। वं अमृततत्त्वात्मिकायै चण्डीपरदेवतायै नमः। अमृतोपहारं परिकल्पयामि। सं सर्वतत्त्वात्मिकायै चण्डीपरदेवतायै नमः। सर्वोपचारपूजान् समर्पयामि। ओम नमश्चण्डिकायै। ओम गं गणपतये नमः। गुं गुरुभ्यो नमः। सं सरस्वत्यै नमः। श्री गुरुभ्यो नमः। अथ सप्तशती प्रथमचरित्रम्। अस्य श्री सप्तशती प्रथमचरित्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्री महाकालीर्देवता, रक्तदन्तिका बीजं, नन्दा शक्तिः, अग्निस्तत्त्वं, ऋग्वेदस्वरूपं, श्री महाकाली प्रीत्यर्थे जपे विनियोगः। ध्यानं खड्गञ्चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिस्सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौरसान् बभूवुश्शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ किञ्चित् सकालञ्च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मुन्मुनिवराश्रमे सोचिन्तयत्तदा तत्र मम त्वाकृष्टचेतसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वः न जानेन प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्तेऽद्या कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितस्सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः
तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्ते न कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रश्रया वनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनस्वजनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्दनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः संत्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवनं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ता यत्ततां विना मम त्वङ्गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोऽज्ञितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखिदौ दृष्टदोषेऽपि विषये मम त्वा कृष्णमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्नु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्ततो भयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् छावतञ्चुषु कनमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषामनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैतत्तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किन्द्विजा यत्स्वभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमभजत्कल्पान्ते भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्मानमुद्यतौ सनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं वेद जननी परा
त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमुत्सन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिः त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतु महेश्वरः विष्णुशरीरग्रहणमहामीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसरो मधुकैटभौ प्रबोधं च जगत्स्वामिनीयतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसाः विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेः शयनात् ततः सददृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोन्मत्तौ व्रीयतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एता वृद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वीसलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयशृणुवदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमः सर्वं श्रीजगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ मध्यमचरित्रम्। अस्य श्रीसप्तशतीमध्यमचरित्रस्य विष्णुरुषिः उष्णिक्छन्दः श्रीमहालक्ष्मीर्देवता दुर्गाबीजं शाकम्भरी शक्तिः वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थे जपे विनियोगः। ध्यानम् अक्षस्रक्परशु गदेषु कुलिशं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रबालप्रभां सेवे सैरिभमर्दिनीमिह महां लक्ष्मीं सरोजस्थिताम्। ओं नमश्चण्डिकायै। ओं ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीरैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्निनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या माहिषेन दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं च प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कोटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा
यदभूच्छाम्भवन्तेजस्तेन जायत तन्मुखं याम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यमैन्द्रेण च भवत् वारुणेन च जङ्घोरुनीतम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य दतौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताङ्गजात् कालदण्डाद्यमोदण्डं पाशं च अम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्यै चर्म च निर्मलं क्षीरोदश्चामलं हारमजरेत तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रेवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ताश्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभुः सकलालोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदातामूचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तुरुदायुधाः आह्किमेतदिति क्रोधादाभाष्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयान्त्विषा पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जा निस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः उदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो महासुरः अयुतानां शतैः षड्भिः भाष्कलो युयुधेरणे गजवाजिसहस्रौघैरणेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुधैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्चाशक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्याः खड्गैः परशुपट्टिशैः केचिच्च चक्षुपुशक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः स्वापि देवि ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेदनिजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोऽधुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्बिन्दिपालासिपट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा च अन्यान् अकर्षयत् केचिद्विधा कृताः तीक्ष्णैः खड्गपातैस्तथा परे विपोधितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरमुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौखेन कृताः केचिद्रणाजिरे
श्येनानुकारिणः प्राणान् मुमुचुस्त्रितशार्दनाः केषां चिद्बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीत परमायुधाः ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत् समाहरणः शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाचयं स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो मुरारीनमसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वितीयः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः अथ तृतीयोऽध्यायः। ओं ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चुक्षुरः कोपाद्ययो योद्धुमथाम्बिकां स देवीं शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्चेदजधनुः सद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वा नमाशुकैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावततां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य बभाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तेन तच्छतधानीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्त्रितशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाधृतं हुंकाराभिहतं भूमौ पातयामास निष्प्रभम् भग्नां शक्तिन्निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साक्षिणत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीङ्गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोत्थतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यञ्च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाने तु स्वसैन्यमहिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यदावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुन्नमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप जननाद च वेगभ्रमणविक्षुन्नमहीतस्य व्यशीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वथा धुतशृङ्गविभिन्नाश्च खण्डं खण्डं युयुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसो चलाः इति क्रोधसमात्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तम्बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्यो यावत्तस्साम्बिका शिरः चिनत्ति तावत्पुरुषः खड्गपानिरदृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मनासार्थं ततः सोऽभून्महागजः करेण च महासिंहं तञ्चकर्षजगर्ज च कर्षतस्तु करं देवीं खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं
पपौ पुनः पुनश्चैव जहासारुणलोचन ननर्दचासुरस्सोऽपि बलवीर्यमदोद्धतः विशानाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरं देव्युवाच गर्जगर्जक्षणं मूढमधु यावत् पिबाम्यहं मया त्वयि हते त्रैवा गर्जिष्यन्त्याशु देवता ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैव मताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात्तदा अर्धनिष्क्रान्त एवाति देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नृतुश्चाप्सरो गणाः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः। गुं गुरुभ्यो नमः। सं सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। अथ चतुर्थोऽध्यायः। ऋषिरुवाच शक्रादयः सुरगणान् हेतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीस्वयं सुकृतिनां भवनेषु लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जातां त्वां नतास्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्य मे तत्किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयान्ति सकलेषु मखेषु देवी स्वाहा शिवैः पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनीतेन्द्रियतत्त्वसारैः मोक्षार्तिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्गजुषां निधानमुद्गीतरम्यपदपाठवतां च साम्नां देवि त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालमुद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयति कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवती प्रसन्ना धर्म्यानि देवि सकलानि सदैव कर्माण्यत्याधृतः प्रतिदिनं सुकृतीकरोति स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदाननुदेवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय दयार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किन्न भवती प्रकरोति भस्मा सर्वासुरानरिषु यत्प्रहिनोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानि करविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्डयोग्याननं तव विलोकयतान्तदेतत् दुर्वृत्तवृत्तशमनं तव देविशीलं रूपं तथैतदविचिन्त्य मतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा परमनिष्ठुरता च दृष्टा तय्येवि देवि वरदे भुवनत्रयेऽपि
त्रैलोक्यमेतदखिलं रिपुनाशनेनात्रातुं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तमस्माकमुन्मदसुरारि भवन्नमस्ते। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापद्या निस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे भ्रामणेनात्मशूलस्य उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुपूजिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्निहतः शत्रुः अस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरि संस्मृता त्वन्नो हिंसेधाः परमापदः यश्च मर्त्यस्तवैरेभिः स्वां स्तोष्यत्यमलानने तस्य वित्तर्धि विभवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेधा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवतु वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते ह्रीं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चतुर्थः। जगदम्बार्पणमस्तु। ओं गं गणपतये नमः। गुं गुरुभ्यो नमः। सं सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। अथ चण्डी सप्तशती पाठाङ्क उत्तमचरित्रम्। अस्य श्री सप्तशती उत्तमचरित्रस्य रुद्र ऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता भ्रामरी बीजं भीमाशक्तिः सूर्यस्तत्त्वं सामवेदस्वरूपं श्रीमहासरस्वती प्रीत्यर्थे जपे विनियोगः। ध्यानम् घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ नमश्चण्डिकायै। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृतामतबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं स्मरन्ति स्म पराजितां तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुभुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै बुभृतां लक्ष्मै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्ते देव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धति दैत्यतापि तैरस्माभिरीशा च सुरैर्न मन्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापतो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्या नृपनन्दना सा ब्रवीत्तान् सुरान् सुभ्रुः भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिव। स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समैतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या विसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं तदर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराजा भासयन्ती हिमाचलम्। नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वरा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्रतां भवान् द्रष्टुमर्हति। यानि रत्नानि मनयोगजाश्वादीन वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं तानि ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंस संयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमहानीतं यदासीद्वेधसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् छत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानाम शक्तिरीशत्वया हृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निश्चापि ददौ तुभ्यः मग्निशोचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः सतता चण्डमुण्डयोः प्रेमयामास सुग्रीवं दूतं देव्या महासुरः इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने ताञ्च देवीं ततः प्राहश्लक्ष्णं मधुरया गिरा दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदाह शृणुष्वदतु मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः
तथैव गजरत्नं च हृतं देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चैः श्रवसं यन्तत्प्रणीपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु उरगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजां वा विनिशुम्भमुरुविक्रमं भज त्वं चञ्चलापाङ्गिरत्नभूतानि वैयुतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्राययेदन्धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किन्त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयिव त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षुननिर्धूता गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा न त्वं गच्छ मयोक्तं तेदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु यत् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये पंचमः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ षष्ठमोऽध्यायः। ऋषिरुवाच इत्याकर्ण्यवचो देव्यासदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्णासुरराट् ततः न क्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशु त्वं ससैन्यपरिवारितः तामानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते वरः सहन्तव्यो मरोवापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ठ्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्छै प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येषा केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किन्ते करोम्यहं। ऋषिरुवाच इत्युक्तसोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसाचकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततोऽधुतसडः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्याः सवाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघान स महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरङ्कोष्ठादन्येषां धुतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयतं कृत्स्नं देवी केसरिना तव चुकोपधैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुलैः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये षष्ठमः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ सप्तमोऽध्यायः। ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुयुरभ्युद्यतायुधाः तदृशुस्ते ततो देवीमीषद्दास्यां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने
ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः अकृष्टचापासिधरा तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मशीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्य ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तासिपाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपचर्मपरीधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीनमभक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राही योधुघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैः शर्वयन्त्यति भैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमुपोधयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां महात्मनां ममर्धभक्षयच्चान्यानन्यांश्चात्ताडयात्तदा असिना निहताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणान्निपातितं दृष्ट्वा चण्डोऽभिदुद्रावन्ताङ्कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबहूनि घनोधरम् ततो जहाजातिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरसेनासिनाच्छिनत् अथ मुण्डोऽभ्यदावत्तां दृष्ट्वा चण्डन्निपातितं तमप्यपातयद्भूमौ सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डन्निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टः समिश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिर्वाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सप्तमः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ अष्टमोऽध्यायः। ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयिते श्वसुरेश्वरः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्याः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यः सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्टा तत्सैन्यमतिभीषणं जास्वनैः पूरयामास धरणे गगनान्तरं ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तान्नादनम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानान्नादापूरितदिङ्मुखाः निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेशकुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणशक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुं नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैव इन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा
ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम्। ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादनी सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन्निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवतुमिच्छतः बलाबले पाद्दतच्चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छतु तृप्यन्तु मच्छिवाः पिशितेन वः यतो नियुक्तो दैत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यतः कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिवृष्टिभिः ववर्षुरुद्धतामर्षास्तान् देवीममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाध्मादधनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोधितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणी चाकरोच्छत्रून् येन येन स्मधावतिः माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्तीन् महासुरान् नारसिंही च राजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चकादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्स्य शरीरतः समुत्पतितमेदिन्यां तत्प्रमाणो महासुरः युधे स गदापानिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाह तस्याशु बहुतुस्रावशोणितं समुत्तस्तु ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जाता तद्वीर्यबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमन्यशिरो यदा ननाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा ये वाहनत्पृथक् मातृः क्वापसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तो हस्तेनाः सञ्चतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत्ततो देवा भयमा जग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरम् उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिता भक्षयन्ती चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षेनरक्तो गमिष्यति भक्ष्यमानस्त्वया चोग्रणचोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वाजगानाथ गदया तत्र चण्डिकां न चास्यावेदनाञ्चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात् बहुसुस्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तपातान् महासुराः तांश्चकादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसभिरुष्टिभिः जघान रक्तबीजं तञ्चामुण्डा पीतशोणितं सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतलमवापुस्त्रितशा नृप तेषां मातृगणो जाताननर्ता सृग्मदोद्धतः इति श्रीमार्कण्डेयपुराणे सापर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः अथ नवमोऽध्यायः। राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजनिपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच
చకారకోపమతులం రక్తబీజే నిపాతితే శుంభాసురో నిశుంభశ్చ హతేష్వన్యేషు చాహవే హన్యమానం మహాసైన్యం విలోక్యామర్షముద్వహన్ అభ్యధావన్నిశుంభోథ ముఖ్యయా సురసేవయా తస్యాగ్రతస్తథా పృష్ఠే పార్శ్వయోశ్చ మహాసురాः సందష్టౌష్టపుటాः క్రుద్ధాः హంతుం దేవీముపాయయుః ఆజగామ మహావీర్యः శుంభో విశ్వబలైర్వృతः నిహంతుం చండికాకోపాత్ కృత్వా యుద్ధం తు మాతృభిः తతో యుద్ధమతీవాసీద్ దేవ్యా శుంభనిశుంభయోः శరవర్షమతీవోగ్రం మేఘయోరివ वर्षतोः चिच्चेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशतं खड्गं चर्मजादाय सुप्रभम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमं निशुम्भस्याशु चिच्चेद चर्मचाप्यश्च चन्द्रकं छिन्ने चर्मनि खड्गे च शक्तिं जिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी तच्छाप्यचूर्णयत् अविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सोऽपि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तं मायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां सरथस्तस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनं गां तथोपदिशो दश ततः काली समुत्पत्त्यं गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेणुः शुम्भः कोपं परं ययौ दूरात्मंस्तिष्ठतिष्ठेत् व्याजहाराम्बिका यदा तदा जयेत्यभिहतं देवैराकाशसंस्थितैः शुम्भेनागत्वया शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ती वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तलोकत्रयान्तरं निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्ताञ्चरान् देवीं शुम्भस्तत्प्रहिताञ्चरान् चिच्छेदस्वशुरैरुग्रैः शतशोधसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेन अभिजघानतं सतताभिहतो भूमो मूर्छितो निपिपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीं कालीं केसरणं तथा पुनश्च कृत्वा बाहूनामयुतं धनुजेश्वरः चक्रायुतेन दितिजश्चादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशुरैः सायकांशतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुं दैत्यसेना समावृताः तस्यापतत एवाशु गदां चिच्छेदचण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरिमर्दनं हृदि विव्याधशूलेन वेगायुद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदया निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सा वपतद्भुवि ततः सिंहश्च कादोघृतं शिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शिखि निर्भिन्ना केचुन्नेशुर्महासुरः ब्रह्माणी मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चैन्द्रियहस्ताग्रविमुक्तेन तथा परे केचिद्विनेशरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये नवमः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः संसरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ दशमोऽध्यायः। ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भक्रुद्धो ब्रवीद्वचः बलाबले पाद्दुष्टत्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे त्वतिमानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनो जग्मुरेकैवासीत् तदाम्बिका। देव्युवाच अहं विभूत्या बहुभिर्हरूपैर्यदा स्थिता तत्संहृन्तं मयैकैव तिष्ठाम्याजे स्थिरो भव। ऋषिरुवाच ततः प्रवृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शरवर्षैः शितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्रेन्द्र तत्प्रतीघातकर्तृभिः।
ముక్తాని తేన చాస్త్రాని దివ్యాని పరమేశ్వరి బభంజలీలయైవోగ్రహుంకారోచ్చారణాదిభిः తతః శరశతైర్దేవీమాచ్ఛాదయతసోऽసురः సోऽపి తత్కుపితా దేవీ ధనుశ్చిచ్ఛేదచేషుభిः ఛిన్నేదనుషి దైత్యేంద్ర తథా శక్తిమథా దదే చిచ్ఛేదదేవీ చక్రేణ తామప్యస్య కరే స్థితాం తతః ఖడ్గముపాదాయ శతచంద్రం చ భానుమత్ అభ్యధావత తాం దేవీం దైత్యానామధిపేశ్వరः తస్యాపతత ఏవాశు ఖడ్గం చిచ్ఛేదచండికా ధనుర్ముక్తైశ్చితైర్బాణైశ్చర్మచార్కకరామలం హతాశ్వస్తతతా दैत्यश्चिन्नधन्वा विसारथिः जिग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्ता मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदयाय दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभियतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थिता तत्रापि सा निराधारा युयुधे तेन चण्डिका वियुद्धं केतदा दैत्यश्चण्डिकाय परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेन अम्बिका सह उत्पाट्य भ्रामयामास चिक्षेपधरणीतले संक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तन्ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सकतासुः पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साब्धद्वीपां सपर्वतं ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थमतीवापनिर्मलं चाभवन्नभः उत्पादमेघाः सोल्कायै प्रागाः संस्ते शमञ्ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अबाधयंस्तथैवान्येन नृतुश्चाप्सरोगणाः वपुः पुण्यास्तथा वाता सुप्रभोभूद्दिवाकरः जज्ज्वलुश्चाग्नयः शान्ता शान्तादिग्जनितस्वनाः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये दशमः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः अथ एकादशोऽध्यायः। ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रेसेन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं तुष्टुपुरिष्टलाभाद्विकाशिवक्त्राब्जविकासिताशाः देवि प्रसन्नार्तिहरे प्रसीदा प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयि तदाप्यायिते कृष्णबलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बये तत्काते स्तुतिस्तव्यपरापरोक्तिः सर्वभूतायता देवी भुक्तिमुक्तिप्रदायिनी त्वं स्तुतास्तुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरि नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भाक्षरिके देवि नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीद वैष्णवीरूपे नारायणि नमोऽस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपे नोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे च इन्द्री नारायणि नमोऽस्तुते शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रिर्महामाये नारायणि नमोऽस्तुते मेधे सरस्वतिवरे भूतिभाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्यतेजांसि स्वनेना पूर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानि वा असुरासृग्वपापं का चर्चितस्ते करोज्ज्वलः
शुभाय खड्गो भवतु चण्डिके त्वां नता वयं रोगानशेषानपहंसि तुष्टा ददासि कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताः ह्यश्रयतां प्रयान्ति एतत्कृतं यत्कदनं त्वयाद्यधर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या मम त्वकर्तेति महान्धकारे बिभ्रामयत्येव दतीव विश्वं रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेः नित्यं यथासुरवधा दधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयाश उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदो भव देव्युवाच वरदाहं सुरगणा वरं यं मनसेच्छद तं वृणीध्वं प्रयच्छामि जगतामुपकारकं देवा ऊचुः सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येतौ महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थो नाशयिष्यामि विन्ध्याचलनिवासिनि पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवताः सर्वे मर्त्यलोके च मानवाः स्तुवन्त्यो व्यहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्यामि योनिजा ततश्च तेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाश्च ताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टैः प्राणधारकैः शाकम्भरीति विख्यातं तदा यस्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षां शिक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्या नम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ये षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरि संशयम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये एकादशः जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः अथ द्वादशमोऽध्यायः। देव्युवाच येभिस्तवैश्च मान्नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां शमयिष्याम्यसंशयं मधुकैटपनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तेषां दस्युतो वानराजतः न शस्त्राणलतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं महत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रैतत्पठ्यते सम्यगित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां यथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तथोत्पत्तिः शुभाः पृथक् पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलां पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम उपसर्गाश्रमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नश्च नृभिर्दृष्टसुस्वप्न उपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरण
पठनमुत्तमं दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वं ममैतन्माहात्म्यं मम सान्निध्यकारणं फलपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हनं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मार्षभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वा पितावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वद्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितपोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवानि रातङ्का स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरपो युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनं तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा बुद्धिं प्रयच्छति व्याप्तं तयेतत् सकलं ब्रह्माण्डं मनुजेश्वरं महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिः प्रदा गृहे सैवाभावे तथा लक्ष्मी विनाशायोपजायते स्तुता सम्पूजिता पुष्पैः गन्धधूपादिभिस्तदा ददाति वित्तं पुत्रांश्च पतिं धर्मे तथा शुभाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये 12 जगदम्बार्पणमस्तु। ओं गं गणपतये नमः गुं गुरुभ्यो नमः सं सरस्वत्यै नमः श्रीगुरुभ्यो नमः। अथ 13 ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदन्धार्यते जगत् विद्यातयैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तयैनान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपेहि महाराजः शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गता। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः सनराधिपः प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं निर्विन्नोति ममत्वेन राज्यापहरणेन जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाय नदीपुलिनमास्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं पठं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिञ्चैव निजगात्रासृकुक्षितम् एवं समाराधयतो स्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका। देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो वव्रे नृपो राज्यामविभ्रंशस्य जन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विन्नमानसः ममेत्यहमिति प्राज्ञसङ्गविच्युतिकारकम्। देव्युवाच स्वल्पैरहोभिनृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्यत्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलिषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्या सावर्णिर्भविता मनुः क्लीं ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये 13 जगदम्बार्पणमस्तु। अथ उत्तरन्यासः खड्गिनी शूलिनी घोरागदनी चक्रिणी तथा शङ्खिनी चापनी बाणभुषुण्डि परिगायुधा हृदयाय नमः शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्या निस्वनेन च शिरसे स्वाहा प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी शिखायै वषट् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम्
కవచాయుహుం ఖడ్గశూలగదాదీని యాని చాస్త్రాణి తేంబికే కరపల్లవసంగీనితైరస్మాన్ రక్ష సర్వతః నేత్రత్రయాయ వౌషట్ సర్వస్వరూపే సర్వేషే సర్వశక్తిసమన్వితే భయేభ్యస్త్రాహి నో దేవి దుర్గే దేవి నమోస్తుతే అస్త్రాయ ఫట్ భూర్భువస్వరోం ఇతి దిగ్విమోకః ధ్యానం ఖడ్గం చక్రగదేషు చాపపరిఘాన్ శూలం భుషుండీం శిరః శంఖం సందధతీం కరైస్త్రినయనాం సర్వాంగభూషావృతాం నీలాశ్మద్యుతిమాస్య పాదదశకాం సేవే మహాకాళికాం యామస్తౌత్స్వపితే హరౌ కమలజో హంతుం మధుంకైటభం అక్షస్రక్పరశోకదేషు కులిశం పద్మం ధనుః కుండికాం దండం శక్తిమసించ చర్మజలజం ఘంటాం సురాభాజనం శూలం పాశసుదర్శనే దసతీం హస్తైః ప్రవాళప్రభాం సేవే సైరివమర్దినీమిహ మహాం లక్ష్మీం సరోజస్థితాం ఘంటాశూలహలాని శంఖముసల చక్రం ధనుస్సాయకం హస్తాబ్జైర్దధతీం ఘనాంతవిలసచ్చీతాం శుతుల్యప్రభాం గౌరీదేహ సముద్భవాం త్రిజగతామాధారభూతాం మహా పూర్వామత్ర సరస్వతీమనుభజే శుంభాజిదైత్యార్దినీం. ఓం గం గణపతయే నమః గుం గురుభ్యో నమః సం సరస్వత్యై నమః. అథ పౌరాణిక దేవీ సూక్తం. నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః. నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతా స్మృతాం రౌద్రాయై నమో నిత్యాయై గౌర్యై ధాత్ర్యై నమో నమః. జ్యోత్స్నాయై చేందురూపిణ్యై సుఖాయై సతతం నమః. కళ్యాణ్యై ప్రణతాం వృద్ధ్యై సిద్ధ్యై కూర్మో నమో నమః. నైరుత్యై భూభృతాం లక్ష్మై శర్వాణ్యై తే నమో నమః. దుర్గాయై దుర్గపారాయై సారాయై సర్వకారిణ్యై ఖ్యాత్యై తథైవ కృష్ణాయై ధూమ్రాయై సతతం నమః. అతిసౌమ్యాతిరౌద్రాయై నతాస్తస్యై నమో నమః. నమో జగత్ప్రతిష్ఠాయై దేవ్యై కృత్యై నమో నమః. యా దేవీ సర్వభూతేషు విష్ణుమాయేతి శబ్దితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు చేతనేత్యభిధీయతే నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు బుద్ధిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు నిద్రారూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు క్షుధారూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు ఛాయారూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు శక్తిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు తృష్ణారూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः. इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्ते देव्यै नमो नमः. चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगतु नमस्तस्यै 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 नमो नमः. स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः. या साम्प्रतं चोत्ततदैत्यतापि तैरस्माभिरीचा च सुरैर्न मन्यते. या च स्मृता तत्क्षणमेव हन्ति नः सर्वापतो भक्तिविनम्रमूर्तिभिः. अथ देवी सूक्तं जगदम्बार्पणमस्तु. ओं गम गणपतये नमः गुम गुरुभ्यो नमः सं सरस्वत्यै नमः. चंडी नवार्ण मंत्र जपं करिष्ये. विदाउट उपदेशा दिस मंत्र कांट डू. इन हिंदी नवार्ण मंत्र बिना उपदेश के सिद्धि नहीं होता. इसका जाप और प्रयोग करने के लिए गुरु दीक्षा अनिवार्य है. भक्त केवल पाठ श्रवण और देवी नामस्मरण कर सकते हैं. తెలుగులో నవార్ణ మంత్రం గురు ఉపదేశం లేకుండా జపించరాదు. ఇది చేయడానికి గురు దీక్ష తప్పనిసరి. భక్తులు మాత్రం పారాయణం వినడం, పఠనము, దేవీ నామస్మరణ చేయవచ్చు. ಇನ್ ಕನ್ನಡ ನವಾರ್ಣ ಮಂತ್ರ ಉಪದೇಶವಿಲ್ಲದ ಜಪ ಮಾಡಬಾರದು. ಇದಕ್ಕೆ ಗುರು ದೀಕ್ಷೆ ಅತ್ಯವಶ್ಯಕ.
ಭಕ್ತರು ಪಾರಾಯಣ, ಶ್ರವಣ ಮತ್ತು ದೇವಿ ನಾಮಸ್ಮರಣ ಮಾತ್ರ ಮಾಡಬಹುದು. ಶಿವಾಯ ಗುರವೇ ನಮಃ. ಓಂ ಗಂ ಗಣಪತಯೇ ನಮಃ. ಕುಂ ಗುರುಭ್ಯೋ ನಮಃ. ಸಂ ಸರಸ್ವತ್ಯೈ ನಮಃ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅಥ ರಹಸ್ಯತ್ರಯಂ. ಅಸ್ಯ ಶ್ರೀ ಸಪ್ತಶತೀ ರಹಸ್ಯತ್ರಯಸ್ಯ ಬ್ರಹ್ಮ ವಿಷ್ಣು ರುದ್ರ ಋಷಯಃ ಅನುಷ್ಠುಪ್ ಛಂದಃ ನವದುರ್ಗಾ ದೇವತಾ ಮಹಾಲಕ್ಷ್ಮೀರ್ಬೀಜಂ ಶ್ರೀಃ ಶಕ್ತಿಃ. ಅಭೀಷ್ಟಫಲಸಿದ್ಧ್ಯರ್ಥೇ ಸಪ್ತಶತೀ ಪಾಠ पूर्णफलावाप्त्यर्थे पाठान्ते जपे विनियोगः. अथ प्राधानिकरहस्यं. राजोवाच भगवन्नवतारामे चण्डिकायास्त्वयोदिताः यतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि. आराध्यं यन्मया देव्या स्वरूपं येन तद्विजा विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे. ऋषिरुवाच इदं रहस्यं परमम् अनाख्येयं प्रचक्षसे भक्तोऽसीति न मे किञ्चित् तवावाच्यन्नराधिप. सर्वस्याद्या महालक्ष्मी स्त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता. मातुलिङ्गं गदाङ्खेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि. तप्तकाञ्चन वर्णाभा तप्तकाञ्चन भूषण शून्यं तदखिलं स्वेन पूरयामास तेजसा. शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभाररूपमपरं तमसा केवलेन हि. सा भिन्नाञ्जन संकाशा दंष्ट्रा चिन्तवरानना विशाललोचना नारी बभूव तनुमध्यमा. खड्गपात्रशिरः खेटैरलङ्कृत चतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजं. सा प्रोवाच महालक्ष्मीं तमसीं प्रमदोत्तमां नाम कर्म च मे मातर्देहि तुभ्यं नमो नमः. तां प्रोवाच महालक्ष्मी तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते. महामाया महाकाली महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया. इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योधिते सोष्णुते सुखम्. तामित्युक्त्वा महालक्ष्मी स्वरूपमपरं नृप सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं ददौ. अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ. महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा च धीश्वरी. अथोवाच महालक्ष्मी महाकालीं सरस्वतीं युवां जनयता देव्यौ मिथुने स्वानुरूपतः. इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ. ब्रह्मन् विधे विरिञ्चेति धातरित्याहतं नरं. श्रीः पद्मे कमले लक्ष्मीत्याह माता च तां स्त्रियं. महाकाली भारती च मिथुने सृजतः सह. एतयोरपि रूपाणि नामानि च वदामि ते. नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकाली सितां स्त्रियं. सरुद्रशङ्करस्थानुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनु शास्त्री भाषा स्वराक्षरा. सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते. विष्णुः कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी शुभगा शुभा. एवं युवयतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः. ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीं नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं. स्वरया सह सम्भूय विरिञ्चोण्डमजीजनत् बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान्. अण्डमध्ये प्रधानादिकार्यजातमभूनृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं पुपोषपालयामास तल्लक्ष्म्या सह केशवः. सञ्जहार जगत्सर्वं सह गौर्या महेश्वरः. महालक्ष्मीर्महाराजा सरस्वत्वमयीश्वरी निराकारा च साकारा सैव नानाभिधानभृत् नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित्. इति श्रीमार्कण्डेयपुराणे प्राधानिकरहस्यम्. अथ वैकृतिकरहस्यं. ऋषिरुवाच त्रिगुणातामसी देवी सात्वकी या त्रिधोधिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते. योगनिद्राहरे रुक्ता महाकाली तमोगुणा मधुकैटभनाशार्थं यान्तुष्टा वाम्बुजासनः. दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया. स्फुरद्दसनदंष्ट्रा सा भीमरूपापि भूमिपा. रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियः. खड्गबाणगदाशूलशङ्खचक्रभुजुण्डिभृत् परिघं कार्मुकं शीर्षं निश्चोतद्रुधिरं ददौ. एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरं. सर्वदेव शरीरेभ्यो याविर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्दिनी. श्वेतानना नीलभुजः सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा नीलजङ्घोरुन्मदा. सुचित्रजघना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी. अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणातः करक्रमात्. अक्षमाला च कमलं बाणोऽसिः कुलिशङ्गदा चक्रं त्रिशूलं परशुः शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्म चापं पानपात्रं कमण्डलुः अलङ्कृतभुजा मेभिरायुधैः कमलासनां. सर्वदेवमयीमीशां महालक्ष्मीमिमां नृप पूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत्. गौरीदेहात् समुद्भूता स या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी. दधौ चाष्टभुजा बाणा मुसले
शूलचक्रभृत् शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिपा एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथिनी देवी शुम्भासुरनिबर्हिणी इत्युक्त्वा निस्वरूपानि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः पृथगासां निशामया महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयोः पूज्या पृष्ठतो मिथुनत्रयं विरिञ्चिस्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या हृषीकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्या दशानना दक्षिणेष्टभुजा लक्ष्मीर्महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिपा दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यो च सम्पूज्या सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी नवास्याः शक्तयः पूज्यास्तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजयेज्जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारैर्गन्धपुष्पैस्तथाक्षतैः धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृप बलिमांसादिपूजेयं विप्रवर्ज्यामयारिते तेषां किल सुरामांसैर्नोक्ता पूजा नृप क्वचित् प्रणामाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागे ग्रतो देव्याश्चिन्नशीर्षं महासुरं पूजयेन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धर्ममीश्वरं वाहनं पूजयेद् देव्या धृतं येन चराचरं ततः कृताञ्जलिर्भूत्वा सुवीतचरितैर्मयैः एकेन वा मध्यमेनैकेनेतरयोरिह चरितार्थं तु न जपेज्जपं छिद्रमवाप्नुयात् स्तोत्रमन्त्रैस्तु वेदे मां यदि वा जगदम्बिकां प्रदक्षिणनमस्कारान् कृत्वा मूर्ध्निं कृताञ्जलिः क्षमापयेज्जगद्धात्रीर्मुहुर्मुहुरतीन्द्रितः प्रतिश्लोकञ्च जुहुयात् पायसं तिलसर्पिषा जुहुयात् स्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हविः भूयो नामपदैर्देवीं पूजयेत् सुसमाहितः प्रयतः प्राञ्जलिः प्रह्वः प्रणम्यारोप्य चात्मनि सुचिरं भावयेदीशां चण्डिकां तन्मयो भवेत् एवं यः पूजयेत् भक्त्या प्रत्यहं परमेश्वरीं भुक्ता भोगान्यथा कामं देवी सायुज्यमाप्नुयात् येन पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्व लोकमहेश्वरीं यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि इति श्रीमार्कण्डेयपुराणे वैकृतिकरहस्यम् अथ मूर्तिरहस्यम् ऋषिरुवाच नन्दा भगवती नाम या भविष्यति नन्दजा सास्तुता पूजिता भक्त्या वशीकुर्याज्जगत्त्रयं कनकोत्तमकान्तिः सा सुकान्तिकनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलांशुकपादाब्जैरलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मी सा श्रीर्मुक्ताम्बुजासना या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहं रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पतिन्नारी वानुरक्ता देवी भक्तं भजेज्जनं वसुधेन विशाला सा सुमेरुयुगलस्तनी दीर्घौ लम्बावती स्थूलौ तावतीव मनोहरौ कर्कशावती कान्तौ तौ सर्वानन्दपयोनिधि भक्तान् सम्पाययेद्देवी सर्वकामदुघौ स्तनौ खड्गपात्रं च मुसलं लाङ्गुलं च बिभर्ति सा आख्याता रक्तचामुण्डा देवी योगेश्वरीति च अनया व्याप्तमखिलं जगत्स्वावरजङ्गमम् इमां यः पूजयेद्भक्त्या सव्याप्नोति चराचरम् आधितेयैमन्नित्यं रक्तदन्त्यावपुस्तवं तं सा परिचरेद्देवी पतिं प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभिस्त्रिवली विभूषिततनूदरी सुकर्कशसमोत्तुङ्गवृत्तपीनघनस्तनी मुष्टिं शिलीमुखापूर्णं कमलं कमलालया पुष्पपल्लवमालादिफलाढ्यं शाकसञ्चयं काम्यानन्तरसैर्युक्तं क्षुत्रुन्मृत्युज्वरापहं कार्मुकं च स्फुरत्कान्तिबिभ्रती परमेश्वरी शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता विशोकादुष्टतमनी शमनी दुरितापः उमा गौरी सती चण्डी कालिका सापि पार्वती शाकम्भरीस्तु वन्ध्यायन् जपन् सम्पूजयन्नमन् अक्षय्यमश्नुते शीघ्रमन्नपानमृतं फलं भीमापि नीलवर्णाप दंष्ट्रादशनभासुरा विशाललोचना नारी वृत्तपीनपयोधरा चन्द्रहासं च डमरुं शिरः पात्रं च बिभ्रति एकवीरा कालरात्रिस्रैवोक्ता कामदास्तुता तेजोमण्डलदुर्दर्शा भ्रामती चित्रकान्तिभृत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरपाणिस्सा महामारी इति गीयते इत्येतामूर्तयो देव्यायाः ख्यात्या वसुधाधिप जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः इदं रहस्यं परमं न वाच्यं कस्यचित् त्वया आख्यानं दिव्यमूर्तीनाम् अभीष्टफलदायकं तस्मात् सर्वप्रयत्नेन देवीं जपनिरन्तरं सप्तजन्मार्जितैर्घोरैर्ब्रह्महत्यासमैरपि पाठमात्रेण मन्त्राणां मुच्यते सर्वकिल्बिषैः देव्या ध्यानं मया ख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् इति श्रीमार्कण्डेयपुराणे खिलांश मूर्तिरहस्यं जगदम्बार्पणमस्तु। ओम अपराधस्तवः
अपराधसहस्राणि क्रियन्ते हर्निशं मया पुत्रोऽयमिति मां मत्वा क्षमस्व परमेश्वरी आवाहनं न जानामि विसर्जनं पूजां विधिं न जानामि त्वं गतिः परमेश्वरी यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् क्षन्तुमर्हसि तद्देवि यच्छ मे स्खलितं मनः मन्त्रहीनं क्रियाहीनं भक्तिहीनं परात्परे यत्पूजितं मया देवी परिपूर्णं तदस्तु ते अज्ञानाद्विस्मृतेर्भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे जपं गृहाण देवेशि प्रसीद परमेश्वरी अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु स्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपान् त्वां नमामि परमेश्वरी अम्ब त्वत्सर्ववाक्यानि सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरं तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य प्राणान् सन्धारयाम्यहं गुह्यातिगुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी प्रसन्ना भव सर्वदा सिद्धिर्भवतु मे देवी प्रसन्ना मम सर्वदा अथ धारा संपूर्णम् अनेन श्रीमातृदेव्यम्ब चण्डीपरदेवता परिपूर्णकृपाकटाक्षानुग्रहसिद्ध्यर्थे आचरित श्रवणपारायण पठनपारायणेन कवच अर्गलकीलक नवार्णमन्त्रनामस्मरणसहितेन पौराणिक रात्रिसूक्त श्रवण पठन पूर्वकं पौराणिक देवी सूक्त श्रवण पठन नवार्ण मंत्र नामस्मरण पूर्वक रहस्यत्रय श्रवण पठनान्तं श्री चंडी सप्तशती माला मंत्र राजा श्रवण पाठेन भगवती श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी कामेश्वरी सहित कामेश्वर सहित चंडी परदेवता चरणारविन्दयोः समर्पयामि अनेन एतत् श्रवणपारायणेन महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडी परदेवता सुप्रीता सुप्रसन्नो वरदो भवतु मंगलं श्री महाकाल्यै महालक्ष्म्यै च मंगलं महासरस्वती देव्यै मंगलं च पुनः पुनः मंगलं चंडिके देवी मंगलं परमेश्वरी मंगलं जगतां माता मंगलं सर्वमंगले श्रीमात्रे नमः यं यं स्पृशामि हस्ताभ्यां यं यं पश्यामि चक्षुषा स एव दासतां याति यदि शक्रन् समोऽपि वा। ॐ सर्वं श्री जगदम्बार्पणमस्तु।